जय श्री कृष्णा, राम राम, हर हर महादेव, जय माता दी। आप सभी का स्वागत है दिव्य भक्ति मंत्रा। आज की वीडियो में हम वर्णन करेंगे विष्णु सहस्त्रनामावली का। जो आपको यह सहस्त्रनामावली पसंद आती है तो please like, share and subscribe करें और कमेंट बॉक्स में बताएं कि आपको कौन सा नाम पसंद आया। श्री विष्णु सहस्त्रनामावली। शान्तकारं भुजगशयनं पद्मनाभं सुरेशं विश्वधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिभिर्ध्यानगम्यं वन्दे विष्णु भवभयहरं सर्वलोकैकनाथम्। ॐ गणपतये नमः। श्री गणेशाय नमः। ॐ विश्वस्मै नमः। ॐ विष्णवे नमः। ॐ वषट्काराय नमः। ॐ भूतभव्यभवत्प्रभवे नमः। ॐ भूतकृते नमः। ॐ भूतभृते नमः। ॐ भावाय नमः। ॐ भूतात्मने नमः। ॐ भूतभावनाय नमः। ॐ पुतात्मने नमः। ॐ परमात्मने नमः। ॐ मुक्तानां परमाय गतये नमः। ॐ अव्ययाय नमः। ॐ पुरुषाय नमः। ॐ साक्षिणे नमः। ॐ क्षेत्रज्ञाय नमः। ॐ अक्षराय नमः। ॐ योगाय नमः। ॐ योगविन्दां नेत्रे नमः। ॐ प्रधानपुरुषेश्वराय नमः। ॐ नार्षे वपुषे नमः। ॐ श्रीमते नमः। ॐ केशवाय नमः। ॐ पुरुषोत्तमाय नमः। ॐ सर्वाय नमः। ॐ शर्वाय नमः। ॐ शिवाय नमः। ॐ स्थाण्वे नमः। ॐ भूतादये नमः। ॐ निधये अव्ययाय नमः। ॐ संभवाय नमः। ॐ भावनाय नमः। ॐ भर्त्रे नमः। ॐ प्रभवाय नमः। ॐ ईश्वराय नमः। ॐ स्वयंभुवे नमः। ॐ शंभवे नमः। ॐ आदित्याय नमः। ॐ पुष्कराक्षाय नमः। ॐ महाश्वनाय नमः। ॐ अनादिनिधनाय नमः। ॐ धात्रे नमः। ॐ विधात्रे नमः। ॐ धातुरुत्तमाय नमः। ॐ अप्रमेयाय नमः। ॐ ऋषिकेशाय नमः। ॐ पद्मनाभाय नमः। ॐ अमरप्रभवे नमः। ॐ विश्वकर्मणे नमः। ॐ मनवे नमः। ॐ त्वष्ट्रे नमः। ॐ स्थविष्ठाय नमः। ॐ स्थिविराय ध्रुवाय नमः। ॐ अग्राह्याय नमः। ॐ शाश्वताय नमः। ॐ कृष्णाय नमः। ॐ लोहिताक्षाय नमः। ॐ प्रतर्दनाय नमः। ॐ प्रभुत्ताय नमः। ॐ त्रिककुबद्धाम्ने नमः। ॐ पवित्राय नमः। ॐ मंगलाय परस्मै नमः। ॐ ईशानाय नमः। ॐ प्राणदाय नमः। ॐ प्राणाय नमः। ॐ ज्येष्ठाय नमः। ॐ श्रेष्ठाय नमः। ॐ प्रजापतये नमः। ॐ हिरण्यगर्भाय नमः। ॐ भूगर्भाय नमः। ॐ माधवाय नमः। ॐ मधुसूदनाय नमः। ॐ ईश्वराय नमः। ॐ विक्रमिणे नमः। ॐ धन्विने नमः। ॐ मेधाविने नमः। ॐ विक्रमाय नमः। ॐ क्रमाय नमः। ॐ अनुत्तमाय नमः। ॐ दुराधर्षाय नमः। ॐ कृतज्ञाय नमः। ॐ कृतये नमः। ॐ आत्मवते नमः। ॐ सुरेशाय नमः। ॐ शरणाय नमः। ॐ श्रमणे नमः। ॐ विश्वरेत्से नमः। ॐ प्रजाभवाय नमः। ॐ अह्ने नमः। ॐ संवत्सराय नमः। ॐ व्यालाय नमः। ॐ प्रत्ययाय नमः। ॐ सर्वदर्शनाय नमः। ॐ अजाय नमः। ॐ सर्वेश्वराय नमः। ॐ सिद्धाय नमः। ॐ सिद्धये नमः। ॐ सर्वादये नमः। ॐ अच्युताय नमः। ॐ वृषाकपये नमः। ॐ अमेयात्मने नमः। ॐ सर्वयोगिनिः श्रिताय नमः। ॐ वस्वे नमः। ॐ वसुमनसे नमः। ॐ सत्याय नमः। ॐ समात्मने नमः। ॐ संमिताय नमः। ॐ समाय नमः। ॐ अमोघाय नमः। ॐ पुण्डरीकाक्षाय नमः। ॐ वृषकर्मणे नमः। ॐ वृषाकृतये नमः। ॐ रुद्राय नमः। ॐ बहुशीर्षे नमः। ॐ बभ्रवे नमः। ॐ विश्वयोनये नमः। ॐ शुचिश्रवसे नमः। ॐ अमृताय नमः। ॐ शाश्वतस्थाणवे नमः। ॐ वरारोहाय नमः। ॐ महातपसे नमः। ॐ सर्वगाय नमः। ॐ सर्वविद्वान्वे नमः। ॐ विश्वक्सने नमः नाय नमः। ॐ विश्वक्सेनाय नमः। ॐ जनार्दनाय नमः। ॐ वेदाय नमः। ॐ वेदविद्ये नमः। ॐ अव्यंगाय नमः। ॐ वेदांगाय नमः। ॐ वेदविद्ये नमः। ॐ कवये नमः। ॐ लोकाध्यक्षाय नमः। ॐ सुराध्यक्षाय नमः। ॐ धर्माध्यक्षाय नमः। ॐ कृताकृताय नमः। ॐ चतुरात्मने नमः। ॐ चतुर्व्यूहाय नमः। ॐ चतुर्दष्ट्राय नमः। ॐ चतुर्भुजाय नमः। ॐ भ्राजिष्णवे नमः। ॐ भोजनाय नमः। ॐ भूकर्त्रे नमः। ॐ सहिष्णवे नमः। ॐ जगद्दिग्जाय नमः। ॐ अनघाय नमः। ॐ विजयाय नमः। ॐ जेत्रे नमः। ॐ विश्वयोनये नमः। ॐ पुनर्वस्वे नमः। ॐ उपेन्द्राय नमः। ॐ वामनाय नमः। ॐ प्रांशवे नमः। ॐ अमोघाय नमः। ॐ शुचये नमः। ॐ ऊर्जिताय नमः। ॐ अतीन्द्राय नमः। ॐ संग्राहे नमः। ॐ सर्गाय नमः। ॐ धृतात्मने नमः। ॐ नियमाय नमः। ॐ यमाय नमः। ॐ वेद्याय नमः। ॐ वैद्याय नमः। ॐ सदायोगिने नमः। ॐ विरघ्ने नमः। ॐ माधवाय नमः। ॐ मध्वे नमः। ॐ अतीन्द्रियाय नमः। ॐ महामायाय नमः। ॐ महोत्साहाय नमः। ॐ महाबलाय नमः। ॐ महाबुद्धये नमः। ॐ महावीर्याय नमः। ॐ महाशक्तये नमः। ॐ महाद्युतये नमः। ॐ अनिर्देश्य वपुषे नमः। ॐ श्रीमते नमः। ॐ अमेत्यात्मने नमः। ॐ महाद्रिद्रगे नमः। ॐ महेश्वासाय नमः। ॐ महिर्भर्त्रे नमः। ॐ निवासाय नमः। ॐ सतां गतये नमः। ॐ अनिरुद्धाय नमः। ॐ सुरानन्दाय नमः। ॐ गोविन्दाय नमः। ॐ गोविन्दां पतये नमः। ॐ मरीचये नमः। ॐ दमनाय नमः। ॐ हंसाय नमः। ॐ सुपर्णाय नमः। ॐ भुजगोत्तमाय नमः। ॐ हिरण्यनाभाय नमः। ॐ सुतपसे नमः। ॐ पद्मनाभाय नमः। ॐ प्रजापतये नमः। ॐ अमृत्यवे नमः। ॐ सर्वदृशे नमः। ॐ सिंहाय नमः। ॐ संधात्रे नमः। ॐ संधिमते नमः। ॐ स्थिराय नमः। ॐ अजाय नमः। ॐ दुर्मषणाय नमः। ॐ शास्त्रे नमः। ॐ विश्रुतात्मने नमः। ॐ सुरारिघ्ने नमः। ॐ गुरुवे नमः। ॐ गुरुत्तमाय नमः। ॐ धाम्ने नमः। ॐ सत्याय नमः। ॐ सत्यपराक्रमाय नमः। ॐ निमिषाय नमः। ॐ अनिमिषाय नमः। ॐ स्त्रग्विणे नमः। ॐ वाचस्पतये उदार्धिये नमः। ॐ अग्रणे नमः। ॐ ग्रामण्ये नमः। ॐ श्रीमते नमः। ॐ न्यायाय नमः। ॐ नेत्रे नमः। ॐ समीराणाय नमः। ॐ सहस्रमूर्धने नमः। ॐ विश्वात्मने नमः। ॐ सहस्राक्षाय नमः। ॐ सहस्रपदे नमः। ॐ आवर्तनाय नमः। ॐ निवृत्तात्मने नमः। ॐ संवृत्ताय नमः। ॐ संप्रमर्दनाय नमः। ॐ अहः संवर्तकाय नमः। ॐ वह्नये नमः। ॐ अनिलाय नमः। ॐ धरणीधराय नमः। ॐ सुप्रसादाय नमः। ॐ प्रसन्नात्मने नमः। ॐ विश्वद्रगे नमः। ॐ विश्वभुजे नमः। ॐ विभवे नमः। ॐ सत्कर्त्रे नमः। ॐ सत्कृताय नमः। ॐ साध्वे नमः। ॐ जन्वे नमः। ॐ नारायणाय नमः। ॐ नाराय नमः। ॐ असंख्येयाय नमः। ॐ अप्रमेयात्मने नमः। ॐ विशिष्टाय नमः। ॐ शिष्टकृते नमः। ॐ शुचये नमः। ॐ सिद्धार्थाय नमः। ॐ सिद्धसंकल्पाय नमः। ॐ सिद्धिदाय नमः। ॐ सिद्धिसाधनाय नमः। ॐ वृषाहिणे नमः। ॐ वृषभाय नमः। ॐ कपीन्द्राय नमः। ॐ भूरिदक्षिणाय नमः। ॐ सोमपाय नमः। ॐ अमृतपाय नमः। ॐ सोमाय नमः। ॐ पुरुजित्ते नमः। ॐ पुरुषोत्तमाय नमः। ॐ विनयाय नमः। ॐ जयाय नमः। ॐ सत्यसन्धाय नमः। ॐ दाशार्हाय नमः। ॐ सात्वन्तां पतये नमः। ॐ जीवाय नमः। ॐ विनयिताक्षाक्षिणे नमः। ॐ मुकुन्दाय नमः। ॐ अमितविक्रमाय नमः। ॐ अम्बोनिधये नमः। ॐ अनन्तात्मने नमः। ॐ महोदधिशयाय नमः। ॐ अनन्तकाय नमः। ॐ अजाय नमः। ॐ महार्हाय नमः। ॐ स्वाभव्याय नमः। ॐ जितामित्राय नमः। ॐ प्रमोदनाय नमः। ॐ आनन्दाय नमः। ॐ नन्दनाय नमः। ॐ नन्दाय नमः। ॐ सत्यधर्मणे नमः। ॐ त्रिविक्रमाय नमः। ॐ महर्षि कपिलाचार्याय नमः। ॐ कृतज्ञाय नमः। ॐ मेदिनीपतये नमः। ॐ त्रिपदाय नमः। ॐ त्रिदशाध्यक्षाय नमः। ॐ महाशृङ्गाय नमः। ॐ कृतान्तकृते नमः। ॐ महावराहाय नमः। ॐ गोविन्दाय नमः। ॐ सुषेणाय नमः। ॐ कनकाग्निने नमः। ॐ गुह्याय नमः। ॐ गभीराय नमः। ॐ गहनाय नमः। ॐ गुप्ताय नमः। ॐ चक्रगदाधराय नमः। ॐ वेत्से नमः। ॐ स्वांगाय नमः। ॐ अजिताय नमः। ॐ कृष्णाय नमः। ॐ दृढाय नमः। ॐ संकर्षणाय नमः। ॐ अच्युताय नमः। ॐ वरुणाय नमः। ॐ वारुणाय नमः। ॐ वृक्षाय नमः। ॐ पुष्कराक्षाय नमः। ॐ महामनसे नमः। ॐ भगवते नमः। ॐ भगघने नमः। ॐ आनंदिने नमः। ॐ वनमालिने नमः। ॐ हलायुधाय नमः। ॐ आदित्याय नमः। ॐ ज्योतिरादित्याय नमः। ॐ सहिष्णवे नमः। ॐ गतिसत्तमाय नमः। ॐ सुधन्वने नमः। ॐ खण्डपराश्वये नमः। ॐ दारुणाय नमः। ॐ द्रविणाप्रदाय नमः। ॐ दिवस्पृशे नमः। ॐ सर्वद्रग्व्यासाय नमः। ॐ वाचस्पतये नमः। ॐ आयोनिजाय नमः। ॐ त्रिसाम्ने नमः। ॐ सामगाय नमः। ॐ सामाय नमः। ॐ निर्वाणाय नमः। ॐ भेषजाय नमः। ॐ भिषजे नमः। ॐ संन्यासकृते नमः। ॐ शमाय नमः। ॐ शान्ताय नमः। ॐ निष्ठाशान्तिपराणाय नमः। ॐ शुभांगाय नमः। ॐ शान्तिदाय नमः। ॐ स्त्रष्ट्रे नमः। ॐ कुमुदाय नमः। ॐ कुलेशाय नमः। ॐ गोहिताय नमः। ॐ गोपत्ये नमः। ॐ गोपत्रे नमः। ॐ वृषभाक्षाय नमः। ॐ वृषप्रियाय नमः। ॐ अनिवर्तिने नमः। ॐ निवृत्तात्मने नमः। ॐ संक्षिप्त्रे नमः। ॐ क्षेमकृते नमः। ॐ शिवाय नमः। ॐ वत्सवक्षसे नमः। ॐ श्रीवासाय नमः। ॐ श्रीपतये नमः। ॐ श्रीमतां वराय नमः। ॐ श्रीदाय नमः। ॐ श्रीशाय नमः। ॐ श्रीनिवासाय नमः। ॐ श्रीनिधये नमः। ॐ श्री विभावानयाय नमः। ॐ श्रीधराय नमः। ॐ श्रीकराय नमः। ॐ श्रेयसे नमः। ॐ श्रीमते नमः। ॐ लोकत्रयाश्रयाय नमः। ॐ सुवक्षाय नमः। ॐ स्वङ्गाय नमः। ॐ शतानन्दाय नमः। ॐ नन्दिने नमः। ॐ ज्योतिर्गणेश्वराय नमः। ॐ विजितात्मने नमः। ॐ विधेयात्मने नमः। ॐ सत्कृते नमः। ॐ छिन्नसंशयाय नमः। ॐ उदीर्णाय नमः। ॐ सर्वतश्चक्षुषे नमः। ॐ अनिशाय नमः। ॐ शाश्वतस्थराय नमः। ॐ भूषयाय नमः। ॐ भूषणाय नमः। ॐ भूतये नमः। ॐ विशोकाय नमः। ॐ शोकनाशनाय नमः। ॐ अर्चिष्मने नमः। ॐ अर्चिताय नमः। ॐ अर्चिष्मते नमः। ॐ कुंभाय नमः। ॐ विशुद्धात्मने नमः। ॐ विशोधनाय नमः। ॐ अनिरुद्धाय नमः। ॐ अप्रतिरथाय नमः। ॐ प्रद्युम्नाय नमः। ॐ अमितविक्रमाय नमः। ॐ कालनेमि निघ्ने नमः। ॐ वीराय नमः। ॐ शौर्याय नमः। ॐ सुरजनेश्वराय नमः। ॐ त्रिलोकात्मने नमः। ॐ त्रिलोकेशाय नमः। ॐ केशवाय नमः। ॐ केशिघ्ने नमः। ॐ हरये नमः। ॐ कामदेवाय नमः। ॐ कामपालाय नमः। ॐ कामिने नमः। ॐ कान्ताय नमः। ॐ कृतागमाय नमः। ॐ अनिर्देश्य वपुषे नमः। ॐ विष्णवे नमः। ॐ वीराय नमः। ॐ अनंताय नमः। ॐ धनंजयाय नमः। ॐ ब्रह्मण्याय नमः। ॐ ब्रह्मकृते नमः। ॐ ब्रह्मिणे नमः। ॐ ब्रह्मणे नमः। ॐ ब्रह्म विवर्धनाय नमः। ॐ ब्रह्मविद्ये नमः। ॐ ब्रह्मणाय नमः। ॐ ब्रह्मिणे नमः। ॐ ब्रह्मज्ञाय नमः। ॐ ब्राह्मणप्रियाय नमः। ॐ महाक्रमाय नमः। ॐ महाकर्मणे नमः। ॐ महातेजसे नमः। ॐ महोरगाय नमः। ॐ महाक्रत्वे नमः। ॐ महायज्वने नमः। ॐ महायज्ञाय नमः। ॐ महाहविषे नमः। ॐ स्तव्याय नमः। ॐ स्तवप्रियाय नमः। ॐ स्तोत्राय नमः। ॐ स्तुतये नमः। ॐ स्तोत्रे नमः। ॐ रणप्रियाय नमः। ॐ पूर्णाय नमः। ॐ पूरयित्रे नमः। ॐ पुण्याय नमः। ॐ पुण्यकीर्तये नमः। ॐ अनाम्याय नमः। ॐ मनोज्वाय नमः। ॐ तीर्थकराय नमः। ॐ वसुरेत्से नमः। ॐ वसुप्रदाय नमः। ॐ वसुप्रदाय नमः। ॐ वासुदेवाय नमः। ॐ वस्वे नमः। ॐ वसुमनसे नमः। ॐ हविषे नमः। ॐ सदत्तये नमः। ॐ सत्कृतये नमः। ॐ सत्ताय नमः। ॐ सद्दुतये नमः। ॐ सत्परायणाय नमः। ॐ सत्परायणाय नमः। ॐ शूरसेनाय नमः। ॐ यदुश्रेष्ठाय नमः। ॐ सन्निवासाय नमः। ॐ सुयामुनाय नमः। ॐ भूतावासाय नमः। ॐ वासुदेवाय नमः। ॐ सर्वासुनिलयाय नमः। ॐ अनलाय नमः। ॐ दर्पघने नमः। ॐ दर्पदाय नमः। ॐ दर्पताय नमः। ॐ दुर्धराय नमः। ॐ अपराजिताय नमः। ॐ विश्वमूर्तये नमः। ॐ महामूर्तये नमः। ॐ दीप्तमूर्तये नमः। ॐ अमूर्तिमत्ते नमः। ॐ अनेकमूर्तये नमः। ॐ अव्यक्ताय नमः। ॐ शतमूर्तये नमः। ॐ शताननाय नमः। ॐ एकाय नमः। ॐ नेकाय नमः। ॐ सवाये नमः। ॐ काये नमः। ॐ कश्मे नमः। ॐ यश्मे नमः। ॐ तश्मे नमः। ॐ पद्मनुत्तमाय नमः। ॐ लोकबन्धवे नमः। ॐ लोकनाथाय नमः। ॐ माधवाय नमः। ॐ भक्तवत्सलाय नमः। ॐ सुवर्णवर्णाय नमः। ॐ हेमंगाय नमः। ॐ वरंगाय नमः। ॐ चंदनागतिने नमः। ॐ विरघ्ने नमः। ॐ विष्माय नमः। ॐ शून्याय नमः। ॐ घृताशिषे नमः। ॐ अचलाय नमः। ॐ चलाय नमः। ॐ अमानिने नमः। ॐ मानदाय नमः। ॐ मान्याय नमः। ॐ लोकस्वामिने नमः। ॐ त्रिलोकत्रिके नमः। ॐ सुमेधसे नमः। ॐ मेधजाय नमः। ॐ धन्याय नमः। ॐ सत्यमेधसे नमः। ॐ धराधराय नमः। ॐ तेजवृषाय नमः। ॐ द्युतिधराय नमः। ॐ सर्वशस्त्र वराय नमः। ॐ प्रग्रहाय नमः। ॐ निग्रहाय नमः। ॐ व्यग्राय नमः। ॐ नेकशृंगाय नमः। ॐ गदाग्रजाय नमः। ॐ चतुर्मूर्तये नमः। ॐ चतुर्बाहवे नमः। ॐ चतुर्व्यूहाय नमः। ॐ चतुर्गतये नमः। ॐ चतुरात्मने नमः। ॐ चतुर्भावाय नमः। ॐ चतुर्वेदविद्ये नमः। ॐ एकपदे नमः। ॐ समावर्ताय नमः। ॐ निवृत्तात्मने नमः। ॐ दुर्जयाय नमः। ॐ दुरतिक्रमाय नमः। ॐ दुर्लभाय नमः। ॐ दुर्गमाय नमः। ॐ दुर्गाय नमः। ॐ दुरावासाय नमः। ॐ दुरारिघ्ने नमः। ॐ शुभांगाय नमः। ॐ लोकसारंगाय नमः। ॐ सुन्दतवे नमः। ॐ तन्तुवर्धनाय नमः। ॐ इन्द्रकर्मणे नमः। ॐ महाकर्मणे नमः। ॐ कृतकर्मणे नमः। ॐ कृतागमाय नमः। ॐ उद्धवाय नमः। ॐ सुंदराय नमः। ॐ सुन्दाय नमः। ॐ रत्ननाभाय नमः। ॐ सुलोचनाय नमः। ॐ अर्काय नमः। ॐ वाजस्नाय नमः। ॐ शृंगिणे नमः। ॐ जयंताय नमः। ॐ सर्वविजयते नमः। ॐ सुवर्णबिन्दवे नमः। ॐ अक्षोभ्याय नमः। ॐ सर्ववागेश्वराय नमः। ॐ महाहृदाय नमः। ॐ महागर्ताय नमः। ॐ महाभूताय नमः। ॐ महानिधये नमः। ॐ कुमुदाय नमः। ॐ कुंदराय नमः। ॐ कुंदाय नमः। ॐ पर्जन्याय नमः। ॐ पावनाय नमः। ॐ अनिलाय नमः। ॐ अमृताशाय नमः। ॐ अमृतवपुषे नमः। ॐ सर्वज्ञाय नमः। ॐ सर्वतोमुखाय नमः। ॐ सुलभाय नमः। ॐ सुव्रताय नमः। ॐ सिद्धाय नमः। ॐ शत्रुजिते नमः। ॐ शत्रुतापनाय नमः। ॐ न्यग्रोधाय नमः। ॐ उटुम्बराय नमः। ॐ अश्वत्थाय नमः। ॐ चाणूरान्ध्री निषूदनाय नमः। ॐ सहस्त्रचीषे नमः। ॐ सप्तजिह्वाय नमः। ॐ सप्तेधशे नमः। ॐ सप्तवाहनाय नमः। ॐ अमूर्तये नमः। ॐ अनघाय नमः। ॐ अचिन्त्याय नमः। ॐ भयकृते नमः। ॐ भयनाशनाय नमः। ॐ अणवे नमः। ॐ बृहते नमः। ॐ कृशाय नमः। ॐ स्थूलाय नमः। ॐ गुणभृते नमः। ॐ निर्गुणाय नमः। ॐ महत्ते नमः। ॐ अधृताय नमः। ॐ स्वधृताय नमः। ॐ स्वाश्याय नमः। ॐ प्राङ्वश्याय नमः। ॐ वंशवर्धनाय नमः। ॐ भारभृते नमः। ॐ कथिताय नमः। ॐ योगिने नमः। ॐ योगीशाय नमः। ॐ सर्वकामदाय नमः। ॐ आश्रमाय नमः। ॐ श्रमणाय नमः। ॐ क्षमाय नमः। ॐ सुपर्णाय नमः। ॐ वायुवाहनाय नमः। ॐ धनुर्धराय नमः। ॐ धनुर्वेदाय नमः। ॐ दण्डाय नमः। ॐ दमयित्र्यै नमः। ॐ दमाय नमः। ॐ अपराजिताय नमः। ॐ सर्वसहाय नमः। ॐ नियन्त्रे नमः। ॐ नियमाय नमः। ॐ यमाय नमः। ॐ सत्त्ववत्यै नमः। ॐ सात्विकाय नमः। ॐ सत्याय नमः। ॐ सत्यधर्मपरायणाय नमः। ॐ अभिप्रायाय नमः। ॐ प्रियाहराय नमः। ॐ अर्हाय नमः। ॐ प्रियकृते नमः। ॐ प्रीतिवर्धनाय नमः। ॐ विहाय सगतये नमः। ॐ ज्योतिषे नमः। ॐ सुरचये नमः। ॐ हुत्तुभुजे नमः। ॐ विभवे नमः। ॐ रवे नमः। ॐ विरोचनाय नमः। ॐ सूर्याय नमः। ॐ सवित्रे नमः। ॐ रविलोचनाय नमः। ॐ अनंताय नमः। ॐ हुतभुजे नमः। ॐ भूकत्रे नमः। ॐ सुखदाय नमः। ॐ नेकजाय नमः। ॐ अग्रजाय नमः। ॐ अनिर्विण्याय नमः। ॐ सदामर्षिणे नमः। ॐ लोकाधिष्ठाय नमः। ॐ अद्युताय नमः। ॐ सनान्नं नमः। ॐ सनातन माये नमः। ॐ कपिलाय नमः। ॐ कपये नमः। ॐ अव्ययाय नमः। ॐ स्वस्तिदाय नमः। ॐ स्वस्तिकृते नमः। ॐ स्वस्तिने नमः। ॐ स्वस्तिभुजे नमः। ॐ स्वस्ति दक्षिणाय नमः। ॐ अरुद्राय नमः। ॐ कुंडलिने नमः। ॐ चक्रिणे नमः। ॐ विक्रमिणे नमः। ॐ ऊर्जित शासनाय नमः। ॐ शब्ददातिगाय नमः। ॐ शब्दसहाय नमः। ॐ शिशिराय नमः। ॐ शर्वरीकराय नमः। ॐ अक्रूराय नमः। ॐ पेशलाय नमः। ॐ दक्षाय नमः। ॐ दक्षिणाय नमः। ॐ क्षमिणां वराय नमः। ॐ विद्यत्माय नमः। ॐ वित्तभयाय नमः। ॐ पुण्यश्रवणकीर्तनाय नमः। ॐ उत्तारणाय नमः। ॐ दुष्कृतिघ्ने नमः। ॐ पुण्याय नमः। ॐ दुःस्वप्न नाशाय नमः। ॐ विरग्ने नमः। ॐ रक्षणाय नमः। ॐ संताय नमः। ॐ जीवनाय नमः। ॐ पर्यवस्थिताय नमः। ॐ अनंतरूपाय नमः। ॐ अनंतक्षये नमः। ॐ चित्तमन्यवे नमः। ॐ भयापहाय नमः। ॐ चतुरस्त्राय नमः। ॐ गभीरात्मने नमः। ॐ विदिशाय नमः। ॐ व्याधिशाय नमः। ॐ दिशाय नमः। ॐ अनादये नमः। ॐ भुवे नमः। ॐ भुवो लक्ष्मये नमः। ॐ सुवीराय नमः। ॐ रुचिरांगदाय नमः। ॐ जननाय नमः। ॐ जन्मादये नमः। ॐ भीमाय नमः। ॐ भीम पराक्रमाय नमः। ॐ आधारनिलयाय नमः। ॐ धात्रे नमः। ॐ पुष्पहासाय नमः। ॐ प्रजाग्राय नमः। ॐ ऊर्ध्वगाय नमः। ॐ सत्पथाचाराय नमः। ॐ प्राणदाय नमः। ॐ प्रणवाय नमः। ॐ पणाय नमः। ॐ प्रमाणाय नमः। ॐ प्राणनिलयाय नमः। ॐ प्राणभृते नमः। ॐ प्राणजीवनाय नमः। ॐ तत्त्वाय नमः। ॐ तत्त्वविद्ये नमः। ॐ एकात्मने नमः। ॐ जन्म मृत्यु जरातिगाय नमः। ॐ भूर्भुवः स्वस्त्रवे नमः। ॐ ताराय नमः। ॐ सवित्रे नमः। ॐ प्रपितामहाय नमः। ॐ यज्ञाय नमः। ॐ यज्ञपतये नमः। ॐ यज्वने नमः। ॐ यज्ञागाय नमः। ॐ यज्ञवाहनाय नमः। ॐ यज्ञभृते नमः। ॐ यज्ञकृते नमः। ॐ यज्ञिने नमः। ॐ यज्ञभुजे नमः। ॐ यज्ञसाधनाय नमः। ॐ यज्ञान्तकृते नमः। ॐ यज्ञगुह्याय नमः। ॐ अन्नाय नमः। ॐ अन्नादाय नमः। ॐ आत्मयोनये नमः। ॐ स्वयं जाताय नमः। ॐ वैखानाय नमः। ॐ सामगायनाय नमः। ॐ देवकी नंदनाय नमः। ॐ स्तस्त्रे नमः। ॐ क्षितिशाय नमः। ॐ पापनाशनाय नमः। ॐ शंखभृते नमः। ॐ नंदकिने नमः। ॐ चक्रिणे नमः। ॐ शार्गधन्वने नमः। ॐ गदाधराय नमः। ॐ रथांगपाणाय नमः। ॐ अक्षोभ्याय नमः। ॐ सर्वप्रहारणा युद्धाय नमः। इति श्री मन्महाभारतस्य अनुशासन पर्वणि भीष्म युधिष्ठिर संवादानुसारिणि श्री विष्णुर्थ दिव्य सहस्त्रनामावली समाप्त। जो आपको ये वीडियो पसंद आई हो तो please like, share and subscribe करें और कमेंट बॉक्स में श्री हरि अवश्य लिखें। देखने के लिए धन्यवाद। जय हिंद, जय भारत।